प्रातः स्मरामि ललितावदनारविन्दं बिम्बादरं मृदुलमौक्तिकशोभिनासम् आकर्णदीर्घनयनं मणिकुण्डलाढ्यं मन्दस्मितं मृगमदोज्ज्वलबालदेशम् प्रातर्भजामि ललिताभुजकल्पवल्लीं रत्नाङ्गुलीयलसतङ्गुलिपल्लवाट्यां माणिक्यहेमवलयाङ्गतशोभमानां पुण्ड्रेक्षुचापकुसुमेषु सृणीर्ददानां प्रातर्नमामि ललिताचरणारविन्दं भक्तेष्टदाननिरतं भवसिन्धुबोतं पद्मासनादिसुरनायकपूजनीयं पद्माङ्गुसध्वजसुदर्शनलाञ्छनाट्यम् प्रातस्तु वे परशिवां ललितां भवानीं त्रय्यन्तवेद्यविभवां करुणानवद्यां विश्वस्य सृष्टिविलयस्थितिहेतुभूतां विश्वेश्वरीं निकमवाङ्मनसातितूरां प्रातर्वतामि ललिते तव पुण्यनाम कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जगदां जननी परेति वाग्देवतेति वचसा त्रिपुरेश्वरीति यश्लोकपञ्चकमितं ललिताम्बिकायाः सौभाग्यतं सुललितं पडदि प्रपाते तस्मै ददाति ललिता जडिति प्रसन्ना विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिम्।